दशकम नंबर 64 गोविंदाभिषेक वर्णनम। आलोक्य शैलोद्धरणादि रूपम् प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन्। गर्गोदितो निर्गदितो निजाय वर्गायता तेन तव प्रभावः पूर्वाधिकस्त्वय्यनुराग येषाम् ऐधिष्ठतावत् बहुमानभारः। ततो वमानोदिततत्त्वबोधः सुराधिराज सह दिव्यगव्या उपेत्य तुष्टावसनष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिनाते। स्नेहस्तुतैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्कितमभ्यषिञ्चते ऐरावतोपाहृतदिव्यगङ्गा पाथोभिरिन्द्रोऽपि च जातहर्षः। जगत्त्रयेशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात्। कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुमगः पुरीं त्वां तां वारुणीं कारणमर्त्यरूपः। ससंभ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतातम् उपागतस्तत्क्षणमात्मगेहं पितावदत्तच्चरितं निजेभ्यः। हरिं विनिश्चित्य भवं तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तद् दुरापमन्यैस्त्वमदीदृशस्तान्।
स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्न खलु गोपसङ्घा स्त्वयैव भूमन् पुनरुद्धृतास्ते। करभदरवदेवं देवकुत्रावतारे परपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मान् पवनपुरनिवासिन् पाहि मामामयेभ्यः। नारायण अखिलगुरो भगवन्नमस्ते।